रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते।
रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते।
रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते।
रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते।
रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते। रामलक्ष्मणो सीता च सुग्रीवो हनुमान् कपि पञ्चेतान् स्मर्तो नित्यं महाबाधा प्रमुच्यते।